ॐ नमो भगवते वासुदेवाय। राजोवाच नूनं भगव आत्मा रामाणां योगसमीरितज्ञानावभर्जितकर्मबीजानामैश्वर्याणि पुनः क्लेशदानि भवितुमर्हन्ति यदृच्छयोपगतानि। ऋषिरुवाच सत्यमुक्तं किन्त्विह वा एकेन मनसोऽद्धा विश्रम्भमनवस्थानस्य शठगिरातैव सङ्गच्छन्ते। तथा चोक्तं न कुर्यात् कर्हिचित् सख्यं मनसि ह्यनवस्थिते यद्विश्रम्भाच्चिराच्चीर्णं च स्कन्दतप ऐश्वरम्। नित्यं ददाति कामस्य छिद्रन्तमनुयेरयः योगिनः कृतमैत्रस्य पत्युर्जायेव पुंश्चले। कामो मन्युर्मदो लोभः शोकमोहभयादयः कर्मबन्धश्च जन्मूलः स्वीकुर्यात् को नु तद्बुधः। अथैवमखिललोकपालललामोऽपि विलक्षणैर्जडवदवधूतवेषभाषाचरितैरविलक्षितभगवत्प्रभावो योगिनां साम्परायविधिमनुशिक्षयन् स्वकलेवरम्। जिहासुरात्मन्यात्मानमसंव्यवहितमनर्थान्तरभावेनान्वीक्षमाण उपरतानुवृत्तिरुपररामा। तस्य हवा एवं मुक्तलिङ्गस्य भगवतर्षभस्य योगमायावासनया देह इमां जगतीम् अभिमानाभासेन सङ्क्रममाणः कोङ्कवेङ्ककुटकान् दक्षिणकर्णाटकान् देशान्। यदृच्छयोपगतः कुटकाचलोपवन आस्य कृताश्मकबल उन्माद इव मुक्तमूर्धजो संवीतयेव विचचार। अथ समीरवेगविधूतवेणुविकर्षणजातोऽग्रदावानलस्तद्वनमालेलिहानः सह तेन ददाह। यस्य किलानुचरितमुपाकर्ण्यकोङ्कवेङ्ककुटकानां राजार्हन्नामोपशिक्ष्य कलावधर्म उत्कृष्यमाणे भवितव्येन विमोहितः स्वधर्मपथमकुतो भयमपहाय कुपथपाखण्डमसमञ्जसं निजमनीषया मन्दः सम्प्रवर्तयिष्यते। येन हवावकलौ मनुजापसदा देवमायामोहिताः स्वविधिनियोगशौचचारित्रविहीना देवहेलनान्यपव्रतानि निज निजेच्छया गृह्णाना अस्नानानाचमनाशौचकेशोल्लुञ्चनादीनि कलिनाधर्मबहुलेनोपहतधियो ब्रह्म ब्राह्मणयज्ञपुरुषलोकविदूषकाः प्रायेण भविष्यन्ति। ते च ह्यर्वाक्तनया निजलोकयात्रयान्धपरम्परयाश्वस्तास्तमस्यन्धे स्वयमेव प्रपतिष्यन्ति। अयमवतारो रजसोपप्लुतकैवल्योपशिक्षणार्थः तस्यानुगुणान् श्लोकान् गायन्ति। अहो भुवः सप्तसमुद्रवत्या द्वीपेषु वर्षेष्वधिपुण्यमेतत् गायन्ति यत्रत्य जना मुरारेः कर्माणि भद्राण्यवतारवन्ति। अहो नु वंशो यशसावदातः प्रय्यव्रतो यत्र पुमान् पुराणः कृतावतारः पुरुषः स आद्यश्च चारधर्मं यदकर्म हेतुम्। कोऽन्वस्य काष्ठामपरोऽनुगच्छेन्मनोरथेनाप्यभवस्य योगी यो योगमाया स्पृहयत्युदस्ताह्यसत्तया येन कृतप्रयत्नाः। इति हस्म सकलवेदलोकदेवब्राह्मणगवां परमगुरोर्भगवत ऋषभाख्यस्य
विशुद्धाचरितमीरितं पुंसां समस्तदुश्चरिताभिहरणं परममहामङ्गलायनमिदमनुश्रद्धयोपचितयानुशृणोत्याश्रावयति वावहितो भगवति तस्मिन् वासुदेव एकान्ततो भक्तिरनयोरपि समनुवर्तते यस्यामेव कवय आत्मानमविरतं विविधवृजिनसंसारपरितापोपतप्यमानमनुसवनम् स्नापयन्तस्तयैव परया निर्वृत्या ह्यपवर्गमात्यन्तिकं परमपुरुषार्थमपि स्वयमासादितन्नो एवाद्रियन्ते भगवदीयत्वेनैव परिसमाप्तसर्वार्थाः राजन्पतिर्गुरुरलं भवतां यदूनां दैवं प्रियः कुलपतिः क्व च किङ्करो वः अस्त्वेवमङ्ग भगवान् भजतां मुकुन्दो मुक्तिं ददाति कर्हिचित् स्मन भक्तियोगम् नित्यानुभूतनिजलाभनिवृत्ततृष्णश्रेयस्य तद्रचनया चिरसुप्तबुद्धेः लोकस्य यः करुणया भयमात्मलोकमाख्यान्नमो भगवते ऋषभाय तस्मै इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां पञ्चमस्कन्धे ऋषभदेवानुचरिते षष्ठोऽध्यायः सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्द गोविन्द।